അങ്ങനെ പഠിച്ച കഷ്ടമല്ല. ശ്ലോകങ്ങൾ കൊണ്ട് സുലഭമാക്കാൻ Okay, I shall start with the prayers. Okay, ma'am? Yes. Ready? Ready. Mami, you can mute. Om Shanti महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः सहनाववतु सहनोभुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्ति शान्ति शान्तिः हरि ओम श्री गुरुभ्यो नमः हरिः ॐ ओके सो टुडे वी विल फिनिश द रेस्ट ऑफ द चैप्टर 15th ओके आई विल स्टार्ट फ्रॉम श्लोका 11 मामी நீங்க ரிபீட் பண்ணுங்க கொஞ்சம் அன்மியூட் பண்ணிக்கோங்க ஸ்லோகா நம்பர் 11 சாப்டர் 15 ஓகே यतन्तो योगिनश्चैनम् यतन्तो योगिनश्चैनम् पश्यन्त्यात्मन्यवस्थितम् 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 पश्यन्त्यात् पश्यन्त्यात्मन्यवस्थितम् पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानः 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 नैनं पश्यन्त्यचेतसः नैनं पश्यन्त्यचेतसः नैनं पश्यन्त्यचेतसः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः नेक्स्ट् भवानीजी यदादित्यगतं तेजः यदादित्यगतं तेजः यदादित्यगतं तेजः जगद्भासयतेऽखिलम् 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 यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ
तत्तेजो विद्धि मामकम् तत्तेजो विद्धि मामकम् तत्तेजो विद्धि मामकम् यदादित्यगतं तेजः जगद्भासयतेखिलम् यदादित्यगतं तेजः जगद्भासयतेखिलम् यदादित्यगतं तेजः जगद्भासयतेखिलम् यच्चन्द्रसि यच्चाग्नौ तत्तेजो विद्धि मामकम् यच्चन्द्रमसि यच्चत्तेजो विद्धि मामकम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् सुधाजी गामा विश्य च भूतानि गामा विश्य च भूतानि गामा विश्य च भूतानि धारयाम्यह मोजसा धारयाम्यह मोजसा पुष्णामि चौषधि सर्वाः पुष्णामि चौषधि सर्वाः पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः सोमो भूत्वा रसात्मकः सोमो भूत्वा रसात्मकः गामा विश्य च भूतानि धारयाम्यह मोजसा गामा विश्य च भूतानि धारयाम्यह मोजसा गामा विश्य च भूतानि धारयाम्यह मोजसा उष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः वेङ्कटरामन्जी अहं वैश्वानरो भूत्वा अहं वैश्वानरो भूत्वा अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः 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 पचाम्यन्नं चतुर्विधम् पचाम्यन्नं चतुर्विधम् पचाम्यन्नं चतुर्विधम् चतुर्विधम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् नेक्स्ट विजयजी सर्वस्य चाहं हृदि सन्निविष्टः यस विजय ओके
सर्वस्य चाहं हृदि सन्निविष्टः सर्वस्य चाहं हृदि सन्निविष्टः मत्तः समृद्धिर्ज्ञान मपोहनं च मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदैश्च सर्वैरहमेव वेद्यः वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् नेक्स्ट महेश जी द्वाविमौ पुरुषौ लोके द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरस्सर्वाणि भूतानि कूटस्थोक्षर उच्यते द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरश्चाक्षर एव च द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरस्सर्वाणि भूतानि कूटस्थोक्षर उच्यते மாமி அன்மியூட் பண்ணிக்கோங்க உத்தம புருஷஸ்த்வன்யஹ उत्तमपुरुषस्त्वन्यग परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य
यो लोकत्रयमाविश्य विवर्तव्यय ईश्वरः विवर्त्यव्यय ईश्वरः उत्तम पुरुषस्त्वन्यः उत्तमपुरुषत्मन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्तव्यय ईश्वरः यो लोकत्रयमाविश्य विवर्त्यव्यय ईश्वरः नेक्स्ट भवानी जी यस्मात् शरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च रतितः पुरुषोत्तमः अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः नेक्स्ट सुधा जी यो मामेवमसम्मूढः यो मामेवमसम्मूढः जानाति पुरुषोत्तमम् ससर्ववित् भजति माम् सर्वभावेन भारत यो मामेवमसम्मूढः
जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत स सर्वविद् भजति माम् सर्वभावेन भारत स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इदमुक्तं मया नघ इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् एतद् बुद्ध्वा बुद्धिमान् स्यात् एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत कृतकृत्यस्य भारत कृतकृत्यस्य भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत अगेन विल रीड टू फ्रॉम श्लोका 11 ऑल ऑफ यू विल रीड द सेम श्लोका विजय जी यू विल स्टार्ट श्लोका 11 यतन्तो योगिनं यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यत्कृतात्मानः नैनं पश्यन्त्यचेतसः गुड नेक्स्ट महेश जी यू विल आल्सो रीड श्लोका नंबर यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः गुड नेक्स्ट आशा जी यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः महेश जी काइंडली म्यूट योरसेल्फ ओ सॉरी नेक्स्ट मामी 11 मामी अनम्यूट பண்ணிக்கோங்க மாமி மாமி அன்மியூட் பண்ணிக்கோங்க यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः
नैनं पश्यन्त्य चेतसः भवानी जी मम्मी म्यूट पण्णिरुंगो यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्य चेतसः सुधा जी यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्य चेतसः यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानः नैनं पश्यन्त्य चेतसः विजयजी 12 श्लोक नंबर 12 आई एम स्टार्टिंग या यू विल बी स्टार्टिंग बिकॉज़ आई स्टार्टेड विद यू यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गुड नेक्स्ट महेश जी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गुड नेक्स्ट अय्यर जी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् विद्धि तत्तेजो विद्धि मामकम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् आशा जी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गुड मामी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् भवानी जी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गुड सुधा जी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकम् गुड वेंकटरामजी यदादित्यगतं तेजः जगद्भासयतेखिलं यच्चन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकम् गुड विजयजी 13 गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः गुड महेश जी गामाविश्य च भूतानि धारयाम्यहम् गामाविश्य च गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः गुड नेक्स्ट अय्यर जी गामा विश्व च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः गुड आशा जी गामा विश्य च भूतानि
धारयाम्यहमोजसा उष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः। गुड मम्मी, अनम्यूट पण्णिक्कोंगो। कामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः। भवानी जी, गामा विश्य च भूतानि, गामा विश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः। भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः। कामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः। नेक्स्ट विजयजी। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचान्यन्नं चतुर्विधम्। पचाम्यन्नं चतुर्विधम्। Can you read it again? Full thing? Yeah. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। Good. Next, Mahesh ji. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। Good. Ahir ji. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। नेक्स्ट् आशा जी। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। गुड मामी, अन्म्यूट पण्णिक्कोंगो। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। गुड भवानी जी। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। पचाम्यन्नं चतुर्विधम्। Can you read the second line once again? प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। गुड सुधा जी। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। गुड वेंकटरामजी। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः
प्राणापानसमायुक्तः पचाम्यन्नं च दुर्विधम्। गुड विजय जी। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। वेरी गुड, गॉट द ट्यून करेक्ट। नेक्स्ट महेश जी। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेद्यैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। नेक्स्ट मामी। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वैदे वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। भवानी जी। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। वेरि गुड। नेक्स्ट सुधा जी। सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम्। सर्वैश्च साकं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत्वे वेदविदेव चाहम्। नेक्स्ट विजय जी। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोक्षर उच्यते। महेश जी। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोक्षर उच्यते। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरश्चाक्षर द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर। अय्यर जी, there is no क्षराल, क्षरश्चाक्षर। हाँ, क्षरश्चाक्षर। What happened to your video? क्षरश, sorry. क्षरश्चाक्षर, हाँ। Yes. द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव। Why you have muted yourself? Please kindly unmute. अय्यर जी, unmute. I can't hear you. அன்மியூட் பண்ணிக்கோங்க. நீங்க படிக்கிறதே கேக்க. Why you are muting? Unmute and read it again. I didn't hear you. One second. Can you hear me now? Yeah, I can hear you. Kindly read it again. द्वाविमौ புருஷௌ லோகே க்ஷரஸ்சாக்ஷர க்ஷரஸ்சாக்ஷர ஏவ ச
Ksharasarvani Bhutani Kutasthokshara Uchyate. Good. Asha ji. Dvavimau Purushau Loke Ksharaschakshara Evacha Ksharasarvani Bhutani Kutasthokshara Uchyate. Good. Mami. Dvavimau Purushau Loke Ksharaschakshara Evacha Ksharasarvani Bhutani Kutasthokshara Uchyate. Good. Bhavani ji. Dvavimau Purushau Loke Ksharaschakshara Evacha Ksharasarvani Bhutani Kutasthokshara Uchyate. Good. Subha ji. Dvavimau Purushau Loke Ksharaschakshara Evacha Ksharasarvani Bhutani Kutasthokshara Uchyate. Dvavimau Purushau Loke Ksharaschakshara Evacha Ksharasarvani Bhutani Kutasthokshara Uchyate. Uttamah Purushastvanyah Paramatmetyudahrutah Yo Lokatrayamavishya Bibartyavyaya Ishwarah. Mami, unmute pannikonga please. Good. Next, Mahesh ji. Uttamah Purushastvanyah Paramatmetyudahrutah Yolokatrayamavishya Vibartyavyaya Ishwarah. Thanks, Ayer ji. Ayer ji. Oh. Okay, Asha ji, are you there? Kindly unmute and read. Uttamah Purushastvanyah Paramatmetyudahrutah Yo Lokatrayamavishya Bibartavyaya Ishwarah. Ayerji, are you there? Okay, Mami. Are you reading? Sir, in a span of half an hour, where are you just exiting and again coming? No, I'm having some problem with my internet here. Sorry. Okay, that's okay. Pena padikva, avra padikva. Ringo, Mama, Mami, avar padikva. No, you have to read the 17th, sir. I'll read twice next time. Oh, no, it's okay. You read the 17th right now. That is, which one is? 17th. Yeah, you have to read the 17th. Paramatmetyudahrutah Yo Lokatrayamavishya Vibartyavyaya Ishwarah. Next, Mami. Uttamah Purushastvanyah Paramatmetyudahrutah Yo Lokatrayamavishya Vibartyavyaya Ishwarah. Good. Bhavani ji. Uttamah Purushastvanyah Paramatmetyudahrutah Yo Lokatrayamavishya Vibartyavyaya Ishwarah. Good. Sudha ji. Uttamah Purushastvanyah Paramatmetyudahrutah Yo Lokatrayamavishya Bibartyavyaya Ishwarah. Next, Venkatramanji. Uttamah Purushastvanyah Paramatmetyudahrutah Yo Lokatrayamavishya Bibartyavyaya Ishwarah. Good. Next, Vijay ji.
यस्मात् शरमति तोहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः गुड महेश जी यस्मात् शरमति तोहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः गुड नेक्स्ट अय्यर जी यस्मात् शरमति तोहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः गुड आशा जी यस्मात् शरमति तोहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः गुड मम्मी यस्माच्छरमति तोगम् अक्षरादपि चोत्तमग अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमग यस्माच्छरमति तोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः गुड सुधा जी यस्मात् क्षरमति तोहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यस्मात् क्षरमति तोहम् अक्षरादपि सोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद भजति माम् स सर्वविद् भजति माम् सर्वभावेन भारत Can you read it again? यो मामेवमसम्मूढः जानाति पुरुषोत्तमं सर्वविद्भजति मां सर्वभावेन भारत गुड महेश जी यू गॉट इट विजय जी या महेश जी ओके यो मामेवम सम्मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत नेक्स्ट अय्यर जी जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत गुड आशा जी यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत यो मामेव सम्मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत गुड भवानी जी यो मामेवमसम् मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत गुड सुधा जी
यो मामेवम सम्मूढः जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत यो मामेवम सम्मूढः जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत नेक्स्ट विजय जी इति गुह्यतमं शास्त्रं इदं उक्तं मया नग एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत वेरी गुड नेक्स्ट महेश जी इति गुह्यतमं शास्त्रं इदं उक्तं मया नग एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत गुड अय्यर जी इति गुह्यतमं शास्त्रं इदमुक्तं मया नगा एतद् भूत्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत गुड आशा जी इति गुह्यतमं शास्त्रं इदमुक्तं मया नगा एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत गुड मम्मी इति गुह्यतमं शास्त्रम् इदमुक्तं मया नग एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत गुड हानि जी इति गुह्यतमं शास्त्रम् इदमुक्तं मया नग एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत कृतकृत्यश्च कृतकृत्यश्च भारत Can you read the second line? एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत गुड मामी நீங்க மியூட் பண்ணிக்கோங்க சுதா इति गुह्यतमं शास्त्रं इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमं शास्त्रं इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत Now each one will read one shloka each. 11, 12. Vijay ji will start with 11. Mahesh ji will continue with the 12th. We'll finish it. Start. Vijay ji, 11th. 11th, okay. Yeah. Shloka number. Yatanto yoginashchainam pashyantyatmanyavastitam yatantopyakritatmanah नैनं पश्यन्त्य चेतसः गुड महेश जी 12 यदा दित्यगदं तेजः जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् अयर जी 13 गामा विश्य च भूतानि धारयाम्यह मोजसा उष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः आशा जी अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् Next, mommy. Sarvasya chagam hridi sannivittaga matta smriti jnanam apoganam cha vedaischa sarvairagam eva vidyogo veda vedyaga vedanta krit veda videva chagam Next, Bhavani ji. Dvavimau purushau loke
शरच्चर सर्वाणि भूतानि कूटस्थोक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विभक्त्यव्यय ईश्वरः। यस्माक्षरमतीतोऽहम् अक्षराधविचोत्तमः अथोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः। यो मामेवमसम्मूढः जानाति पुरुषोत्तमम् स सर्वविद्भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रम् इदमुक्तं मया नख एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। वेरी गुड, यू आर ऑल रीडिंग सो नाइस। In two classes, you have learned one full chapter. Great going. So, thank you, ma'am. Just one question, ma'am. The yes. book that you have, is it different than what we have or is it the same book? Well, this is the book I'm having. I mean, same book. Okay. Got it. Because in the video picture, it looks much bigger than what it is. No. Maybe when I'm putting it like this, it looks different. எல்லாருக்கும் படிச்சதுல சீக்கிரம் சீக்கிரம் வந்து கொடுத்தோம். I mean, you all have got used to those Sanskrit words, I think. That's a great thing. All thanks to you, Maji. No, I'm really happy. You are all really very devoted and you are very sincere. I'm very happy for that. There are so many other inspiring people, so we have to do a little better. There's a little competition, right? I should read without any mistakes. That's spirit, right? The only the big words are becoming little difficult, but otherwise now that small words are automatically coming. Yeah, பழக்கத்துல இப்படி இருக்கும்னு வந்துடுச்சுனா தப்ப வந்துடுறது வேற ஒண்ணும் இல்ல இன்னும். Ma'am, the way your teaching is really meticulous. That's a great compliment. I'm very thankful to you all. Thank you. Repeating two times. Yes. Repeating multiple is helping. Yes. Being a small chapter, we could do, but I think I should do for all the chapters. Yeah. I think even if it takes a little longer, that exercise of repeating two, three times, each one, everyone is doing also, we are chanting. No, that is not. நான் சொல்லி கொடுப்பேன், ஆனாலும் இந்த உன்னோடது வந்து இன்னும் கொஞ்சம் கூட நல்லா இருக்கு. யானே அது திருத்தி விட்டேன். So one small announcement, coming Wednesday, I won't be taking the class. Okay, my husband.